येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन सोपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। अस्माभिः पंचमे यान्निके ईदूदे द्विवचनं प्ररह्यमिति सूत्रे ईषदिव भागः दृष्टः। तत्र प्रश्नः प्राप्तः। किञ्चिदिव पूर्वं गत्वा साक्षादग्रे प्रविशामि अद्य दिनस्य पाठे। तत्र प्रश्नः प्राप्तः असिद्धः प्लुतः तस्यासिद्धत्वात् किं भविष्यति प्लुतानां दीर्घत्वेन मत्वा एव संज्ञा भविष्यति प्ररह्य संज्ञा इत्युक्ते पुनस्तत्र उक्तं सिद्धः प्लुतः स्वरसन्धिषु इति। तर्हि सिद्धः प्लुतः स्वरसन्धिषु इति कथनस्य कः आशयः? प्लुतः प्ररह्या अचिनित्यमित्यत्र प्लुतमाश्रित्य प्रकृतिभावः विधीयते ततो हि कारिणः कार्येण भवितव्यम् अतः प्लुतः सिद्धः इति उत्तरं दत्तम्। तत्र मध्ये अवान्तरत्वेन तस्य प्रयोजनम् इह उक्तं, सिद्धत्वकथनस्य प्रयोजनम् उक्तं। तत्र भाष्यस्य वास्तविक विवक्षितं नास्ति। तर्हि सिद्धः प्लुतः इत्युक्त्वा तत्र पुनः किमतो यत् सिद्धः प्लुतः स्वरसन्धिषु संज्ञाविधौ असिद्धः तस्यासिद्धत्वात् तत्काला एव भवन्ति इत्युत्तरं दह्यते। किमर्थम् एषा आशंका, किमर्थमिदं वक्तव्यम् आपतितम् इति चेत् भवता किमुक्तं सिद्धः प्लुतः स्वरसन्धिषु इत्युक्तं। भोः मया अत्र सन्धिकार्यं नैव क्रियमाणं। किं क्रियते? ईदूदे द्विवचनं प्ररह्यमिति तावत् प्ररह्य संज्ञाविधायकं सूत्रं, सन्धिकार्यसम्पादकं सूत्रं नास्ति। भवता किम् उच्यमानं? सिद्धः क्षन्तव्यः ममैव दोषकारणात् एतदेवं सम्पन्नम्। अत्र इंटरनेट समस्या जाता। अस्तु। हाँ, किमतो यत् सिद्धः प्लुतः स्वरसन्धिषु प्लुतः सिद्धः स्वरसन्धिषु इत्युच्यते। इदं तु संज्ञाशास्त्रं, संज्ञाशास्त्रे प्लुतस्य सिद्धत्वं न भवति खलु इति प्रश्नः। किमर्थमयं प्रश्नः? अस्माभिः गतकक्षायाम् अयमप्यंशः दृष्टः। यथोद्देशं संज्ञापरिभाषं कार्यकालं संज्ञापरिभाषम् इति पक्षद्वयमस्ति। तर्हि एतद्वाक्यं भाष्यकारस्य यथोद्देशं संज्ञापरिभाषम् इति पक्षमाश्रित्य प्रवर्तते। यतोहि यथोद्देशपक्षे संज्ञाशास्त्रं स्वस्थाने एव स्थित्वा वाक्यार्थबोधं जनयति। तर्हि वाक्यार्थबोधस्य कारणं भवति स्वस्थानं। तर्हि स्वस्य स्थाने एव वाक्यार्थबोधः इति कृत्वा अस्य संज्ञाविधायकस्य सूत्रस्य सन्धिविधायकसूत्रे उपस्थितिर्न भवति। भवद्भिः किमुच्यमानं? सन्धिविधायकं सूत्रं षष्ठे अस्ति, संज्ञा तावत् प्रथमे अस्ति। तर्हि सिद्धः प्लुतः सन्धिषु, तर्हि षष्ठे अध्याये कार्ये कर्तव्ये एव सिद्धः प्लुतः। इदं तावत् प्रथमे अस्ति, तर्हि संज्ञाविधौ अयं सिद्धः न भवितुमर्हति इति प्रश्नः। तर्हि यदा यथोद्देशपक्षः स्वीक्रियते तदानीं संज्ञाशास्त्रम् इहैव स्थितम्। इदं सूत्रम् अत्र कार्यकालपक्षे एव विधिशास्त्रं गन्तुं शक्नोति। तर्हि कार्यकालपक्षे एव विधिशास्त्रं गन्तुं शक्नोति चेत् यथोद्देशपक्षे अत्र न गच्छति। यदि न गच्छति विधिशास्त्रं तर्हि अस्य स्थानं प्रथमाध्यायः। तर्हि प्रथमाध्याये वर्तमानस्य संज्ञाशास्त्रस्य कृते तु विधिसूत्रस्य प्लुतस्य सिद्धत्वं न भवितुमर्हति इति प्रश्नः। भोः किमतो यत् सिद्धः प्लुतः स्वरसन्धिषु भवता एतावदुक्त्वापि किमपि प्रयोजनं न साधितं भोः इत्येव प्रश्नः पृच्छ्यते तेन। संज्ञाविधौ असिद्धः, अतः तस्य असिद्धत्वात्, संज्ञाविधौ प्लुतस्य असिद्धत्वात् इदानीं संज्ञाविधायकसूत्रदृष्ट्या द्विमात्रिकः एव अस्ति, त्रिमात्रिकः नास्ति।
द्विमात्रिकः एव अस्ति, सः चिन्तयति प्लुतमपि द्विमात्रिकत्वेन, अतः प्रगृह्य संज्ञां यच्छति इत्युत्तरं दत्तम्। इति यथोद्देशपक्षे सः प्रश्नं पृच्छन् अस्ति, एवमपि असिद्धः एव प्लुतः इति। परन्तु भाष्यकारः अग्रे उत्तरं वदति, तस्य प्रश्नस्य उत्तरत्वेन। वस्तुस्थित्या एतद् उत्तरभाष्यं नास्ति, आशङ्काभाष्यमेव, आक्षेपसाधकभाष्यमिति लिख्यमानम्। आक्षेपसाधनं नाम पूर्वं किमुक्तं, सिद्धः प्लुतः स्वरसन्धिषु इत्युक्तमासीत्। तर्हि तत् साध्यमिदानीं प्लुतस्य सिद्धत्वं वक्तव्यं। कथं सिद्धत्वम् इति चेत् संज्ञाविधौ च सिद्धः। कथं भोः, कथं कार्यकालं हि संज्ञापरिभाषम्। यथोद्देशपक्षे उत्तरं न उच्यते मया, कार्यकालपक्षे उच्यते। यत्र कार्यं तत्रोपस्थितं द्रष्टव्यम्। तर्हि यत्र कार्यविधायकसूत्रमस्ति तत्र एतत् संज्ञासूत्रं गत्वा उपविशति। तर्हि संज्ञाविधायकसूत्रं भिन्नं, कार्यविधायकसूत्रं भिन्नमिति उभयमेव भिन्नं नास्ति, इदानीम् उभयम् एकं जातं। तर्हि प्ररह्यः प्रकृत्या इत्युपस्थितमिदं भवति, ईदूदे द्विवचनं प्ररह्यम् इत्युक्तं भाष्यकारेण। तर्हि प्लुतः प्ररह्या अचिनित्यमिति प्रकृतिभावविधायकसूत्रं प्रति, अर्थात् षष्ठे अध्याये वर्तमाने सूत्रे एतत् सूत्रं प्रविशति। एवम् आगत्य तत्रैव स्थित्वा उभौ मिलित्वैव अर्थं कथयतः। अयं भिन्नः सः भिन्नः इति नास्त्यैव। तर्हि इदानीं प्लुतः प्ररह्या अचिनित्यमिति विधिशास्त्रेण एकात्मतां प्राप्तुवत् सूत्रमस्ति ईदूदे द्विवचनं प्ररह्य। तर्हि प्लुतः प्ररह्या अचिनित्यमिति सूत्रस्य कृते प्लुतः सिद्धः, सत्यं वा? सिद्धः प्लुतः स्वरसन्धिषु। तर्हि प्लुतः प्ररह्या अचिनित्यमिति सूत्रस्य कृते प्लुतः सिद्धः। इदानीम् ईदूदे द्विवचनं प्ररह्यमिति अपि एवं प्लुतः प्ररह्या अचिनित्यमित्यनेन सह एकार्थी भावं प्राप्तवत्, एक मिलितं जातं। तर्हि प्लुतः प्ररह्या इत्यस्य कृते सिद्धश्चेत् अस्यापि कृते सिद्धः एव भविष्यति इति उत्तरं वदन्नस्ति। यदि प्लुतः प्ररह्या इत्यस्य कृते सिद्धः, तर्हि ईदूदे द्विवचनम् इत्यस्य कृतेपि सिद्धः। कथं सिद्धः? कार्यकालं संज्ञापरिभाषम्, यत्र कार्यं तत्रोपस्थितं द्रष्टव्यम् इत्युक्तं भाष्यकारेण। मया अत एव उच्यमानं, कदाचित् प्रश्नः यथोद्देशपक्षेण भवति, उत्तरं कार्यकालेन भवति। यस्मिन् पक्षे प्रश्नः पृष्टः तस्मिन्नेव पक्षे समाधानं कर्तव्यम् इति नियमः भाष्यकारैः न स्वीकृतः। अतः क्वचित् पङ्क्तिरपि अस्ति, पक्षान्तरैरपि परिहारा भवन्ति इति भाष्यपङ्क्तिरस्ति। तस्मात् यथोद्देशपक्षेण सः प्रश्नं पृच्छति, संज्ञाविधौ प्लुतस्य सिद्धत्वं न भवितुमर्हति इति उत्तरं दीयते कार्यकालपक्षेन। कार्यकालं संज्ञापरिभाषमित्याश्रित्य सिद्धः प्लुतः भवति स्वरसन्धिष्वपि इत्युत्तरं दत्तं। तस्मात् ईदूदे द्विवचनं प्ररह्यम् इति प्ररह्यसंज्ञाविधानसन्दर्भे प्लुतः सिद्धः भवति। प्लुतः सिद्धः भवति चेत् इदानीं तत्र त्रिमात्रिकः अस्ति, न तु द्विमात्रिकः। तर्हि प्लुतः सिद्धश्चेत् त्रिमात्रिकः नास्ति, अर्थात् द्विमात्रिकस्य दृष्टिः, त्रिमात्रिके या द्विमात्रिकदृष्टिरासीत् सा गता। पूर्वं प्लुतः असिद्धः इति कृत्वा प्लुतस्य उपरि अपि अस्य सूत्रस्य द्विमात्रिकत्वदृष्टिरासीत्, अतः प्ररह्य संज्ञां यच्छति स्म। परन्तु इदानीं तथा नास्ति, प्लुतः सिद्धः जातः। प्लुतः सिद्धश्चेत् त्रिमात्रिकः अस्तीत्येव भावः भवति। त्रिमात्रिकस्य कृते ईदूदे द्विवचनं प्ररह्यमिति सूत्रं प्ररह्य संज्ञां न करोति। तर्हि तपरकरणं क्रियते चेत् प्लुतस्य प्ररह्य संज्ञा न प्राप्नोति इति दोषः तथैव अवस्थितः। अस्तु, इदानीं पुनः प्रश्नः पृच्छ्यते, अयि भो, भवान् तदारभ्य कोलाहलं कुर्वन् अस्ति, प्लुतस्य प्ररह्य संज्ञा न प्राप्नोति, प्लुतस्य प्ररह्य संज्ञा न प्राप्नोति इति किमर्थम् अपेक्षितं भो, तद्वदतु। यः अर्थात् भवान् एतावत् खादति चेत् तस्य कृते पायसं नोपलभ्यते इति उच्यते चेत् तस्मै किमर्थं पायसम् अपेक्षितम्?
खादितुमपेक्षितम् अयि भो सः शुगर् पेशेण्ट् अस्ति सः न खादत्येव तर्हि किमर्थं तस्मै अपेक्षितम् एष इव स्थितिः अत्रापि प्लुतः प्रर्ह्याचिनित्यमित्यनेन प्लुतस्य प्रर्ह्यसंज्ञा भवेत् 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 इति बहुधा प्रतिज्ञा क्रियमाणा किं प्रयोजनम् इति पुनः प्रश्नः यतोहि संज्ञायाः अभावेपि कार्यं साधयितुं शक्यम् इति प्रश्नकर्तुः आशयः अतः सः पृच्छति किं पुनः प्लुतस्य प्रर्ह्यसंज्ञावचने प्रयोजनम् इति प्लुतस्य प्रर्ह्यसंज्ञां कृत्वा किं प्रयोजनं भोः तदानीम् उत्तरमेतद् दास्यामः प्रकृतिभावः प्रयोजनम् इति प्रर्ह्यसंज्ञा अस्ति चेत् प्रकृतिभावः न भवति प्रकृतिभावः भवति सन्धिर्न भवति इति प्रयोजनं भोः एतद् वक्तुं न शक्नुमः किमर्थं वक्तुं न शक्नुमः प्लुतः अस्ति इति कृत्वैव सन्धिर्न भवति प्रर्ह्यः अस्ति इति कृत्वा सन्धिर्न भवति इति वक्तव्यमेव नास्ति यतोहि सूत्रे पदद्वयमस्ति प्लुतः प्रगृह्याचिनित्यम् यथा प्रर्ह्यसंज्ञा अस्ति चेत् प्रकृतिभावः एवमेव प्लुतसंज्ञा अस्ति चेदपि प्रकृतिभावः तर्हि प्लुतः अस्ति इति कारणेनैव प्रकृतिभावः सिद्धः पुनः प्रर्ह्यसंज्ञा भवेत् येन प्रकृतिभावः भवेत् इत्यादिकं चिन्तनीयमेव नास्ति इति सः वदति तदानीम् अतः भाष्यकारः सम्यक् विचिन्त्य उत्तरं यच्छति किं पुनः प्लुतस्य प्रर्ह्यसंज्ञावचने प्रयोजनं प्रगृह्याश्रयः प्रकृतिभावो यथा स्यात् प्रगृह्याश्रयः प्रकृतिभावः यथा स्यात् भो नास्ति खलु मा भूदेवं प्लुतः प्रकृत्या इत्येव भविष्यति इति सः उक्तवान् प्रश्नकर्तुः उत्तरं प्लुतः प्रकृत्या इत्येव भविष्यति खलु प्रकृतिभावः पुनः प्रर्ह्यसंज्ञायाः किं प्रयोजनम् इति पृष्टे इदानीं स्पष्टं भाष्यकारः उत्तरं यच्छति नैवं शक्यम् उपस्थिते हि दोषः स्यात् नैवं शक्यम् उपस्थिते हि दोषः स्यात् किमस्ति एतत् उपस्थिते हि दोषः स्यात् इति चेत् अप्लुतवदुपस्थिते इत्यत्र पठिष्यति हि आचार्यः इति किञ्चित् तत्र आरब्धम् तर्हि आदौ एतत् पठनीयं चेत् अस्मभ्यं किञ्चित् अन्यदप्यपेक्षितं किम् अप्लुतवदुपस्थिते इति सूत्रं तर्हि तद् दृष्ट्वा किञ्चित् गन्तव्यं भवति अप्लुतवदुपस्थिते इति सूत्रं किं वदति इति चेत् उपस्थितशब्दस्य अनार्ष इति शब्दः इत्यर्थः उपस्थित इज इक्वल टू अनार्ष इति शब्दः आर्षः इत्युक्ते वैदिकः अनार्षः इत्युक्ते वैदिक भिन्नः तर्हि लौकिकः इत्यर्थः तर्हि लौकिकः यः इति शब्दः अर्थात् वेदे भवः वैदिकः लोके भवः लौकिकः तर्हि लोके भवः यः इति शब्दः तादृशे इति शब्दे परतः प्लुतः यः अस्ति सः अप्लुतवद् भवति इति एतत् सूत्रं वदति किं सूत्रम् अप्लुतवदुपस्थिते इति सूत्रं किं वदति उपस्थिते उपस्थितशब्दस्य अनार्ष इति शब्दः इत्यर्थः तर्हि उपस्थिते अनार्ष इति शब्दे परे किं भवति प्लुतः अप्लुतवद्भवति इति सूत्रं वदति तर्हि प्लुतः अप्लुतवद्भवति इत्युक्ते प्लुतं निमित्तीकृत्य यत् कार्यं तत् कार्यं न कर्तव्यम् इत्यर्थः प्लुतं निमित्तीकृत्य किं कार्यं क्रियते प्रकृतिभावः क्रियते तर्हि प्रकृतिभावः न कर्तव्यः इति सूत्रं वदति तर्हि सूत्रम् अप्लुतवद्भवति इति वदति प्लुतः भवति तत्र अर्थात् कश्चिदिदानीं राजा तत्र अस्ति यथा पूर्वम् इदानीं कित्तूरु राणी चन्नम्मा इति स्वातन्त्र्य प्राप्त्यर्थं यैः किं श्रमः कृतः तत्र एका स्त्री अस्ति तस्य पुत्रं नासीत् तर्हि दत्तकं स्वीकृत्य राजवत्वेन तं पुत्रं स्थापितवती
परन्तु राजा कः? सा शिशुरेव, परन्तु कार्यं कः करोति? राज्ञी करोति, तन्माता करोति। तर्हि सः राजवत्, राजप्रकृतिकं कार्यं सः न करोति, परन्तु सः राजवत् तावदेव। हाँ, तद्वदत्रापि अप्लुतवत्, प्लुतः नास्ति इति नाशयः, प्लुतः तत्रैव अस्ति, परन्तु प्लुतं निमित्तीकृत्य यत् कार्यं तत् कार्यं कर्तुं न शक्नुमः। किं कार्यं प्लुतं निमित्तीकृत्य कार्यं? प्रकृतिभावः। तर्हि प्रकृतिभावः न कर्तव्यः। कदा? सर्वदा वा? यदा यदा प्लुतः लभ्यते तदा तदा प्रकृतिभावः न कर्तव्यश्चेत् प्लुतः प्रवृह्यादिनित्यमिति सूत्रमेव व्यर्थं भवति। तर्हि कदा इति चेत् इति शब्दे परे, अनार्ष इति शब्दे परे। यथा एकम् उदाहरणं सुश्लोक इति अस्ति। तर्हि सुश्लोक इति प्लुतः, तस्य अग्रे इति शब्दः अस्ति। अस्यामवस्थायां किं भवेत्? प्लुतः प्रगृह्य अचि प्रकृतिभावं प्राप्नुयात्। परन्तु एतत् सूत्रं किं करोति? प्लुतः अप्लुतवद् भवति इति वदति। तर्हि प्लुतः तत्र अस्ति, परन्तु तस्मिन् सः धर्मः नास्ति, प्लुतत्वम् इति धर्मः नास्ति। तर्हि धर्मः नास्ति चेत् किं भवति? प्लुतं निमित्तीकृत्य प्रकृतिभावो न भवति। प्रकृतिभावः न भवति चेत् आद्गुणः इत्यनेन गुणः भवति। तर्हि सुश्लोकेति इति रूपं सिद्धम्। व्यस्तप्रयोगः नास्ति। सुश्लोक इति सुश्लोकेति इत्येव रूपम्। एतत् कदा? यस्य प्लुतसंज्ञा अस्ति तस्य विषये एव। यदि तु अस्यैव प्रगृह्य संज्ञापि अस्ति, तत्र अप्लुतवदुपस्थिते इति कार्यमेव न करोति। प्रगृह्य संज्ञापि तस्य अस्ति चेत् तत्र किं न करोति? अप्लुतवदुपस्थिते इति कार्यं न करोति। एकम् उदाहरणं दर्शयामि। यथा अग्नि इति अस्ति इति चिन्तयन्तु। अग्निः अग्नि इति द्विवचनं। तर्हि अस्य द्विवचनस्य यदा प्लुतः कृतः अग्नि इति, तर्हि अत्रापि प्लुतस्य अग्रे कः अस्ति? अनार्ष उपस्थितः अस्ति, अनार्ष इति शब्दः। तर्हि अग्नि इति इत्यवस्थायां यदि केवलं प्लुतसंज्ञा, तर्हि अप्लुतवदुपस्थिते इत्यनेन प्लुतः अप्लुतवद् भवति। अप्लुतवद् भवति चेत् अयं प्लुतः इति कृत्वा यः प्रकृतिभावः सः न क्रियते। सः न क्रियते चेत् सवर्णदीर्घे अग्नीति इति रूपं स्यात्। परन्तु तन्नापेक्षितम्। किमपेक्षितम्? अग्नि इति इत्येव अपेक्षितम्। एतत् कथं साधयितुं शक्यते इति चेत् अग्निः अग्नि इति द्विवचनमस्ति। तर्हि द्विवचनस्य अस्य अग्नीति इत्यस्य यदि अस्माभिः प्रगृह्य संज्ञा दीयते, तर्हि तत्र अप्लुतवदुपस्थिते इत्यनेन किमपि कार्यं कर्तुं न शक्यते। तर्हि तत्र अवश्यं प्रकृतिभावः एव भवति इति प्रयोजनमस्ति। तर्हि मया किमुच्यमानं? प्लुतस्य प्रगृह्य संज्ञायां किं प्रयोजनम् इति पृष्टे मया किमुच्यते? उपस्थिते। उपस्थिते इत्युक्ते इति शब्दे परतः प्रकृतिभावो यथा स्यात् सन्धिर्न भवेत् इत्येतदर्थं मया किं क्रियते? प्लुतस्य प्रगृह्य संज्ञा अपेक्षिता इत्युच्यते। अत्र अग्निशब्दः द्विवचनं, प्लुतश्च। तस्य इदानीं यदि प्रगृह्य संज्ञा न स्यात्, तर्हि अप्लुतवदुपस्थिते इत्यनेन इह पुनः सन्धिकार्यमेव स्यात्, यच्च नेष्टम्। पश्यन्तु, इदानीम् अत्र सूत्रार्थः सम्यक् लिखितः अस्ति। उपस्थिते अनार्ष इति शब्दः, तस्मिन् परे प्लुतः अप्लुतवद् भवति। अप्लुतवद् भवति इत्यस्य कः अर्थः भोः? अप्लुतकार्यं यणादिकं करोति, अर्थात प्लुतकार्यं प्रकृतिभावं न करोति, अप्लुतकार्यं यणादिकं करोति। सुश्लोकेति इत्युक्तम्। तत्रैव अग्रे इतोप्येकमस्ति। अग्नि इति
अग्नि इत्यत्र केवलं प्लुतसंज्ञा नास्ति, तेन सह प्रगृह्यसंज्ञा अपि अस्ति। अतः अत्र नित्यं प्रकृतिभावः एव भवति, सन्धिः न भवति इति प्रयोजनम् इति भाष्यकारः अभिप्रेति। पश्यन्तु, अत्र भाष्यमस्ति, कथमस्ति? नैवं शक्यम् यदि भवता उक्तप्रकारेण प्लुतं निमित्तीकृत्य सर्वदा प्रकृतिभावः क्रियते इत्येव स्वीक्रियते, तर्हि उपस्थिते हि दोषः स्यात्। कथं दोषः? अप्लुतवदुपस्थिते इत्यत्र पठिष्यति हि आचार्यः वद्वचनं प्लुतकार्यप्रतिषेधार्थम्। अस्माभिरिदानीमेव पठितम् अप्लुतवत्। अप्लुतवद् इत्यस्य कः अर्थः? प्लुतं निमित्तीकृत्य यत् कार्यं तन्न भवति इति वक्तुम्। प्लुतः प्रतिषेधे हि प्ररिह्य प्लुतप्रतिषेधप्रसङ्गो अन्येन विहितत्वात् इति वदन्नस्ति। मया अप्लुतवदुपस्थिते इत्यत्र किञ्चित् सूत्रं व्यत्यस्त्य अप्लुतवदिति निष्कासयामि, वत् इति निष्कासयामि, अप्लुतः उपस्थिते इति वदामि। कः अर्थः भवति? यदा इति शब्दः पुरतः भवति तदानीं प्लुतस्य स्थाने अप्लुतः विधीयते इत्यर्थः लभ्यते। परन्तु इदं नापेक्षितम्। अप्लुतः न विधीयते, प्लुतः तथैव भवति, परन्तु प्लुतनिमित्तकं कार्यं न भवति इति विवक्षितम्। अतः वत्करणं क्रियते इति अत्र वार्तिककारः अग्रे तत्र सूत्रे अप्लुतवदुपस्थिते इत्यत्र वदति। तस्मात् प्लुतस्य प्रगृह्यसंज्ञा एषितव्या। अवगतं वा? अग्नि इति इत्यत्र यदि भवद्भिः प्रगृह्यसंज्ञा न उच्यते तर्हि अप्लुतवदुपस्थिते इत्यनेन पुनः संधिकार्यं स्यात्, येन अग्नि इति प्रयोगः न स्यात्। अग्नीति रूपं स्यात्, यच्च दुष्टम्। अतः तन्न भवेत् इत्येतदर्थम् अस्माभिः किं कर्तव्यम्? द्विवचनस्य प्रगृह्यसंज्ञायां प्लुतस्यापि ग्रहणं भवेत्, प्लुतस्यापि प्रगृह्यसंज्ञा भवेत् इति वक्तव्यम् इति उक्तम्। पश्यन्तु, तस्मात् प्लुतस्य प्रगृह्यसंज्ञा एषितव्या, प्रगृह्याश्रयः प्रकृतिभावो यथा स्यात्। अस्तु, प्रगृह्याश्रयः प्रकृतिभावः यथा स्यादित्युक्तम्। तर्हि भवदुक्तप्रकारेण तपरकरणं नापेक्षितम् इति सिद्धं खलु। तर्हि तपरकरणे एते दोषाः, प्लुतस्य प्रगृह्यसंज्ञा न भवति इति दोषः, तस्मात् किं करोमि? तपरकरणं न करोमि। ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रं तथैव भवति, सूत्रे कोऽपि व्यत्ययः न क्रियते। इ उ ए द्विवचनम् इति वक्तुं न शक्यते, कष्टं वक्तुम्। इ उ ए द्विवचनं प्रगृह्यं कष्टमेतद् वक्तुम्। अतः तत्र उच्चारणसौकर्याय किं क्रियते? मध्ये दकारः पठ्यते। ईदूदेत्, यथा एदैतोः कण्ठतालु, ओदौतोः कण्ठोष्ठम् इति कथनकाले मध्ये एकः वर्णः एक्स्ट्रा योज्यते। किमर्थम्? उच्चारणे सौकर्यं भवतु इति। तद्वदत्रापि उच्चारणसौकर्याय दकारः पठ्यते, तपरकरणं न क्रियते, तथा वदामः। तदानीं कः क्लेशः इति चेत् तदेव आरब्धं। पश्यन्तु, यदि पुनर्दीर्घाणाम् अतपराणां प्रगृह्यसंज्ञा उच्यते, दीर्घाणाम् अतपराणाम् इत्युक्ते तपरस्तत्कालस्य इति सूत्रस्य इह प्रसङ्गः नास्ति। तादृशाणां यदि प्रगृह्यसंज्ञा इत्युच्यते तर्हि कुत्र दोषः? कुत्र दोषः इति चेत् तदत्र निरूपयति। एवमपि एकार एकः सवर्णान् गृह्णीयात् इति दोषः। किमर्थम् अयं दोषः इति चेत्, भोः माहेश्वरसूत्रे पठिताः सवर्णग्राहकाः, एतत् वयं जानीमः। तर्हि माहेश्वरसूत्रे पठितः अस्ति वा ईकारः? न। ऊकारः अस्ति वा दीर्घः? सः अपि न पठितः। तर्हि कः पठितः? केवलम् एकारः पठितः। तर्हि सवर्णग्रहणं कः कर्तुं शक्नोति? माहेश्वरसूत्रे पठितः। कः पठितः? एकारः पठितः। तर्हि एकारः एव सवर्णान् गृह्णीयात्, ईकार ऊकारौ तु सवर्णं न गृह्णीयाताम्। किं कारणम्?
अनन्त्वात् इति वदति। स्पष्टम् अस्माभिः अत्र किञ्चित् अन्यदपि चिन्तनीयम्। अस्माभिः पूर्वं चिन्तितं जातिपक्षः गुण अभेदकत्वपक्षः गुणभेदकत्वपक्षः इति सर्वं किञ्चित् चिन्तितं। तद्वदत्र भाष्यकारस्य आशयः द्रष्टव्यः भवति। चिन्तयन्तु अत्र इदानीं जातिपक्षः स्वीकृतः इति। जातिपक्षः तपरकरणमपि नास्ति, तपरकरणं नास्ति, जातिः पक्षः। जातिपक्षे ईकारः प्लुतं गृह्णाति वा इति चेत् जातिपक्षेऽपि प्लुतं गृहीतुं न शक्नोति। किमर्थं न शक्नोति? ईत्वरूपजातिः प्लुते नास्ति। तत्र तु त्रिमात्रिक ईकारत्वजातिरस्ति। सत्यं दीर्घ ईकारत्वजातिः प्लुते नास्ति। अतः ईकारः प्लुतं गृहीतुं न शक्नोति, तपरः न क्रियते चेदपि। तर्हि गुण अभेदकत्वपक्षे शक्यते वा? तदानीमपि समानम्। ईकारस्य सवर्णग्राहकत्वरूप किं नास्ति, सामर्थ्यमेव नास्ति, यतोहि सः माहेश्वरसूत्रे न पठितः। तर्हि व्यक्तिपक्षे गुणाः भेदकाः वा भवन्तु गुणाः अभेदकाः वा भवन्तु ईकारः सवर्णं गृहीतुं न शक्नोति। जातिपक्षेऽपि गृह्णाति चेत् कियत् गृहीतुं शक्नोति? षड्भेदं गृहीतुं शक्नोति, ततोप्यग्रे प्लुतं गृहीतुं न शक्नोति। तर्हि भवद्भिः दीर्घाणाम् अतपराणां प्ररिह्यसंज्ञा भवति इत्युच्यते चेदपि किमपि प्रयोजनं नास्ति। तदेव अग्रे वदति, पश्यन्तु। यदि दीर्घाणाम् अतरपराणां प्ररिह्यसंज्ञा उच्येत एवमपि एकारः एव सवर्णान् गृह्णीयात्। अर्थात् इदानीम् एकारः जातिपक्षेऽपि सवर्णं गृहीतुं शक्नोति, एवमेव व्यक्तिपक्षेऽपि गृहीतुं शक्नोति। यतोहि जातिपक्षे एकारः दीर्घः पठितः, दीर्घ एव प्रथमः सः, तत्र पुनः एकारस्य ह्रस्वः नास्ति, सत्यं खलु? अतः स एव पठितः। तर्हि सः सर्वान् गृहीतुं शक्नोति। अतः एत्वजातिमन्तः सर्वे गृह्यन्ते, प्लुतः अपि गृहीतः भवति। परन्तु अन्ये गृहीतुं न शक्नुवन्ति। व्यक्तिपक्षे अपि एकारः एव सवर्णं गृहीतुं शक्नोति, यतोहि सः माहेश्वरसूत्रे अस्ति, अन्ये गृहीतुं न शक्नुवन्ति इति तदेव निरूपितम्। एवमप्यकार एकार एकः सवर्णान् गृह्णीयात्, ईकार उकारौ न गृह्णीयाताम्, किं कारणम्? अनन्त्वात्। अणुत्वरूपधर्मः तेषां नास्ति भोः इत्युक्तम्। अस्तु, तर्हि अतपराणां संज्ञां कृत्वा किमपि प्रयोजनं नास्ति। तर्हि किं कुर्मः? ह्रस्वं पठामः। दीर्घः क्रियते चेत् अयं दोषः खलु। इ उ ए द्विवचनं प्ररह्यम् इति वदामः। इ उ ए इति मास्तु, इ उ ए ह्रस्वं कुर्मः। यदि पुनर्ह्रस्वानाम् अतपराणां प्ररह्यसंज्ञा उच्यते इति पुनः प्रश्नः। अस्तु भो, भवता उक्तः पक्षेषु दोषश्चेत् नूतनं पक्षं स्वीकरोमि, ह्रस्वं गृह्णामि। ह्रस्वं गृह्णामि इति वक्तुः कः आशयः? ह्रस्वः इकारः, ह्रस्वः उकारः, दीर्घ एकारः, एते सर्वेपि माहेश्वरसूत्रे वर्तन्ते। ये माहेश्वरसूत्रे वर्तन्ते ते सवर्णस्य ग्रहणं कर्तुं शक्नुवन्ति। तर्हि व्यक्तिपक्षो वा भवतु जातिपक्षो वा भवतु, गुणाः अभेदकाः भेदकाः यः कश्चन पक्षः भवतु, एते सवर्णं गृहीतुं शक्नुवन्ति। अतः किं करोमि? ह्रस्वानाम् अतपराणां, तपरः क्रियते चेत् केवलं ह्रस्व अकारः गृह्यते। इदानीम् अतः किं वदति सः? ह्रस्वानाम् अतपराणां प्ररह्यसंज्ञा उच्यते इति स्वीकुर्मः। भोः, एवमपि वक्तुं न शक्यते भोः। किमर्थं न शक्यते? अकुर्वहि अत्र, अत्रापि दोषः स्यात्। इदानीम् अकुर्वहि इत्यत्र ह्रस्वः इकारः, अत्र इत्यत्र अकारः अस्ति पुरतः, प्रकृतिभावः अत्र स्यात्। इदानीं यण् सन्धिरेव न स्यात् कुत्रापि। सुधी उपास्य यण् सन्धिर्न स्यात्, कुत्रापि यण् सन्धिर्न स्यात् इति दोषः। कुत्रापि कोऽपि सन्धिर्न स्यात्, इकारस्य उकारस्य सन्धिरेव न स्यात् इति दोषः।
नैवं शक्यम् इहापि प्रसज्येत प्रसज्येत इत्युक्ते यत्र नापेक्षितं तत्रापि स्यात् क्व भोः अकुर्वहि अत्र अकुर्वह्यत्र इकोणचितियन् भविष्यति यदि भवता अतपराणां क्रियते तर्हि अत्रापि दोषः स्यात् तस्मात् किं कर्तव्यं दीर्घाणामेव तपराणां प्रविह्य संज्ञा वक्तव्या तर्हि यथास्ति तद्वदेव सम्यक् अयि भोः यथास्ति तद्वत् सम्यक् चेत् दोषः खलु मया उक्तः कः दोषः दीर्घाणामुच्यमाना प्रविह्य संज्ञा प्लुतानां न प्राप्नोति पुनः सः एव दोषः भवता सः पक्षः स्वीकृतः तर्हि पुनश्च एव दोषः इति प्रश्ने तदानीम् उत्तरं वदतु एवं तर्हि किन्न एतेन यत्नेन यसिद्धः प्लुतः स्वरसन्धिषु इति असिद्धः प्लुतः तस्यासिद्धत्वात् तत्काला एव भवन्ति इति पुनः पूर्वं गतवान् स्व उक्तमं सर्वं निष्कासयति किमुक्तं तेन सिद्धः प्लुतः स्वरसन्धिषु इति उक्तमासीत् पूर्वम् इदानीं तद् निष्कासितवान् सिद्धः नास्ति प्लुतः असिद्धः एव इति स्वीकरोतु अयि भोः भवता एव उक्तं सिद्धः प्लुतः स्वरसन्धिषु तस्मादेव प्लुतः प्ररह्याचिनित्यमित्यनेन प्लुतन्निमित्तीकृत्य प्रकृतिभावः सिद्ध्यति सतो हि कार्यणः कार्येण भवितव्यं एतत् सर्वं भवता इति खलु उक्तम् इदानीमेव तर्हि यदि असिद्धः प्लुतः तर्हि प्लुतमाश्रित्य प्रकृतिभावः कथं कर्तुं शक्यते भोः इति सः पृच्छति एवं तर्हि किन्न एतेन यत्नेन यसिद्धः प्लुतः स्वरसन्धिषु इति असिद्धः प्लुतः तस्यासिद्धत्वात् तत्काला एव भवन्ति इत्युक्ते सः पृच्छति कथं यत्तज्ञापकमुक्तं प्लुतः प्ररह्याचि नित्यमिति भोः भवता एव इतः पूर्वमुक्त्वा आगतं खलु तत्सर्वं किं करोति इति प्रश्ने भोः मया इदानीं तत्र कश्चन अर्थव्यत्ययः स्वीक्रियते कः अर्थव्यत्ययः प्लुतः सिद्धः भवति इति न उच्यते मया यः प्लुतभावी सः सिद्धः भवति इत्युच्यते प्लुतभावी इत्युक्ते यस्य स्थाने अग्रे प्लुतः भविष्यति सः सिद्धः इति स्वीक्रियते यथा मातुः गर्भे शिशुर्भवति तर्हि तस्यामेव अवस्थायां मातापित्रौ उपविश्य किं कुरुतः मम शिशोः एषा संज्ञा इति निर्णयं कुरुतः न जानीतः देवदत्तः उत्पद्यते वा देवदत्ता वा स्त्री वा पुंवा न ज्ञायते अथापि किं कुरुतः पूर्वमेव निर्णयं कृत्वा तदनुकूलवस्त्रादिकं क्रीत्वा रक्षतः तद्वदयमिदानीं पाणिनिः किं करोति यः प्लुतभावी अग्रे प्लुतं प्राप्नोति तं निमित्तीकृत्य प्ररह्य तत्र सिद्धत्वम् उच्यते प्लुतभावी प्रकृत्या प्लुतः प्रकृत्या न प्लुतः प्ररह्याचि नित्यमित्यस्य प्ररह्य सम्यकः अचिपरे प्रकृतिभावं प्राप्नोति इति एकं वाक्यम् अपरं किं यस्य अग्रे प्लुतः भविष्यति सः प्रकृतिभावं प्राप्नोति इत्यर्थः उच्यते अतः अत्र कैयटः लिखति पश्यन्तु प्लुतः भावी यस्य सः प्लुतभावी इत्यस्य कः अर्थः स्थानी स्थानी इत्युक्ते यः इदानीं द्विमात्रिकः सः अग्रे प्लुतं प्राप्नोति इति कृत्वा द्विमात्रिकः एव प्लुतभावी प्लुतः इत्यनेन उच्यते तस्यैव प्रकृतिभावः स्वीक्रियते तस्मादिष्टसिद्धिर्भवति इति किञ्चित् उक्तवान् एवमुक्ते सर्वे दोषाः परिहृताः वा एतावतापि दोषाः न परिहृताः तर्हि पुनरत्र संशयः उदीयते कः संशयः इति चेत् कथं यत्तत् प्रयोजनमुक्तं भवता प्लुतः प्ररह्याचि नित्यमित्यत्र सिद्धः प्लुतः स्वरसन्धिषु इत्युच्यमाने अप्लुतादप्लुतेति वक्तव्यं न भवति अतोरोः अति इति लघुसूत्रं कर्तुं शक्यते इत्युक्तं खलु तत् किं करोति इदानीम् इति प्रश्ने तस्य सर्वस्यापि उत्तरम् अग्रे भाष्यकारः निर्वक्ष्यति तत्सर्वं वयम् अग्रिमे भागे पश्यामः इदानीं मङ्गलं कुर्मः ततः परं भवतां प्रश्नाः सन्ति चेत् अहं द्रक्ष्यामि
योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां मुनीनां पतञ्जलि पतञ्जलिं प्राञ्जलिरानतोऽस्मि। प्राञ्जलिरानतोऽस्मि। केऽपि प्रश्नाः सन्ति?